महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेय वृषिकेश पद्मनाभो वरप्रभुः विश्वकर्मा मनुस्वष्टस्तविष्टस्तविरो ध्रुवः अग्राम्यशाश्वतकृष्णो लोहिताक्ष प्रदत्तनः प्रबोधस्मितबुद्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञकृतिरात्मः सुरेशः शरणं शर्म विश्वरेता प्रजाभवः आहः संवत्सरो व्याळः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिस्तुतः वसोर्वसो नासत्यः समात्मा संवितः समः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बहुरुर्विश्वयोनिः शुचिश्रवाः अमृतशाश्वतस्थाणु वरारोगो महातपाः స్వామివారి అన్నప్రసాదం.